ஸ்ரீ கோதண்டபாணி கோதண்டுப்பா வந்தே வெங்கடசேசாரிய வத்சம்சிரோமணி வாத்து ஸ்ரீவரதாச்சாரிய கருணாநிதிச்சந்திர பாலசூரிய சௌமித்ரிமித்ர भरताभिरताप्तमित्रशत्रुघ्नहे रघुपते तव सुप्रभातं बाष्वानुदेति विकचानि सरोरुहाणि पश्य स्मरन् मधुरकृजित त्वद्वीक्षणोन्मिषितनाभिसरोच वेदो वेदध्वनेः रघुपते तव सुप्रभातं त्वाम्बोधयन्ति परितः श्रुतयः श्रुतीनां सारेण सानुज भवत् प्रतिबोधकेन श्लोकेन कौशिकमुखोद्गलितेन कर्ण पीयूषभद्रघुपते तव सुप्रभातं त्वाम्बोधयन्ति विबुधाः श्रुतिभोग्य वेणुर्वीणामृदङ्गपणवादिततानुवादैः पुत्रै दरासुरवरस्तुतिघोषमित्रैः आकर्ण्यतां रघुपते तव सुप्रभातम् उद्यानवासरसिकाः शुकशारिकाद्याः यद्या हरे हरिति द्विजघोषहद्धैः विदततीह तवापदान पद्ये द्विजा रघुपते तव सुप्रभातं ब्रह्मा शिवशतमकश्च मकाश नौघेहि त्वद्वाम प्रतिपालयन्ति त्वत्पादपङ्कजशिशे विषवो विशेष भक्तैर्जुजैर्घुपते तव सुप्रभातं सूर्येन्दुसन्निधिवशादिव देवसङ्घ सोत्फुल्लवक्त्रकमलाञ्जलिकुङ्कु कुङ्क्मलोकैः मन्दारसुन्दरकरैः प्रतिपाल्य तेर्चा बद्धाधरैः रघुपते तव सुप्रभातं तीर्थाभिषेकपरिशुद्धदियोर्चकास्ते पूर्णाभिषेककलशापरिचारकाश्च स्तुत्वा भवन्तमभिषेकमुखोपचार चर्योत्सुका रघुपते तव सुप्रभातं सीतामुखेन्दुसविदेऽपि सदा प्रसन्नं मन्दस्मितेन मधुरं सुदयेव लोकैः लम्बालकालिलललितं तव वक्त्रपद्मं संशोभतां रघुपते तव सुप्रभातं श्रीकोसलेश्वरपुराकृतभाग्यराशे श्रीकोसलेन्द्रतनयानयनाभिराम साकेतसाधुकुलकाङ्गितकल्पकश्रीः सीतामनोहरमणि

चण्डीरवपिण्डितसाण्डचाण्ड कोदण्डदण्डवरमण्डितबाहुदण्ड श्रीखण्डचर्चिततनो तव सुप्रभातम् इत्थं वेङ्कटशेषेण सुप्रभातस्तुतीकृता श्रीरामचरणाम्बुजोजयुगभूषा समर्पिता नीलोत्पलानि सरस्वीभ्य सङ्कुचन्ती सापत्रपाणि तव दृक्तुलयोर्विलासे धामानि तेजविकचानि सरोरुहाणि श्रीरामच न्द्रदयिते तव सुप्रभातं प्रातः सुवर्णमणितर्पणनायिकास्य वीक्षां वदन्ति सुधियः शुभमेव पत्युः सर्वं त्वदाननविलोकनतोऽस्य सिद्ध्येत् उत्तिष्ठमैतिलसुते तव सुप्रभातम् इति श्रीकोदण्डपाणिसुप्रभातं समाप्तम्